विष्णुर्वाच भवः शिवो हरो रुद्रः पुरुषः पद्मलोचनः अर्थितव्यः सदाचारः सर्वशम्भुर्महेश्वरः ईश्वरः स्थाणुरीशानः सहस्रासः सहस्रपातः वरीयानवरदो वन्द्यः शङ्करः परमेश्वरः गंगाधराः शूलधराः प्रार्थेकप्रयोजनाः सर्वज्ञाः सर्वदेवादि गिरिधन्वा जटाधराः चन्द्रापीडश्चन्द्रमौलिर्विद्वान् विश्वामरेन्द्राः वेदान्तसारसन्दोः कपाली नीललोहिताः ध्यानाधारो अपरिच्छेद्यो गौरीभर्ता गणेश्वराः अष्टमूर्तिर्विश्वमूर्ति स्त्रीवृगाः सवृगसाधनाः ध्यानगम्यो दृढप्रज्ञो देवदेव स्त्रीलोचनाः वामदेवो महादेवाः पाण्डुः परिदृढो दृढाः विश्वरूपो विरूपाक्षो वागीशाः शुचिरन्त्राः सर्वप्रणयसंवादी वृषङ्काको वृषवाहनाः ईशाः पीनाकी कटवाङ्गी चित्तरवेशश्चिरन्तनाः तमोहरो महायोगी गुप्ता ब्रह्माङ्गहरजटी कालकालः कृतिवासाः सुभगः प्रणवात्मकाः उन्मत्तवेषश्चक्षुषयो दुर्वासाः समरनाशनाः दृढायुधाः स्कन्दगृहुः परमेष्टिपरायणाः अनादिमध्यनिधनो गिरीशो गिरिबान्धवाः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमोत्तमाः सामान्यदेवः कोदण्डी नीलकण्ठः प्रस्वदी विशालाक्षो मृगव्याघ्रः सुरेशः सूर्यतापनाः धरं कर्माक्षं कक्षेत्रं भगवान् भगनेत्रभिता उग्रः पशुपतिस्ताक्ष्र्या प्रियभक्ताः प्रियन्वदाः दाता दायाकरो दक्षाः कपर्दी कामशासनाः शमशाननिलय सूक्ष्माः शमशानस्थो महेश्वराः लोककर्ता भूपतिर्महाकर्ता महौषधी पुत्रो गोपतिर्गोप्ता ध्यानगम्य पुरातनाः नीतिः सुनीतिः शुद्धात्मा सोम सोमरताः सुखी सोमपो अमृतपाः सोमो महानीतिर्महामतिः अजातशत्रुरालोकाः संभाव्यो हव्यवाहनाः लोककारो वेदकाराः सूत्रकारः सनातनाः महर्षिः कपिलाचार्यो विश्वदीप्ति स्त्रीलोचनाः पिनाकपाणि भूदेवाः स्वस्तिदाः स्वस्तिकृत सदा त्रिधामासो भगाः सर्वाः सर्वज्ञाः सर्वगोचराः ब्रह्मग्रीग विश्वश्रीक स्वर्गाः कर्णिकारः प्रियः कविः शाखो विशाखो गोशाखाः शिवो नैकः कर्तुः समाः गंगापलो बोधको भावाः सकलस्थपतिस्त्राः विजितात्मा विधेयात्मा भूतवाहन सारथिः स गणो गणकार्यश्च सुकीर्तिश्छिन्न संशयाः कामदेवः कामपालो भस्मोदधूलिविग्रहः भस्मप्रियो भस्मसायी कामी कान्ताः कृतागमाः समायुक्तो निर्वहितात्मा धर्मयुक्तः सदाशिवः चतुर्बाहुर्दुरावासो दुरासदाः दुर्गमो दुर्लभो दुर्गाः सर्वायुधविशारदाः अध्यात्मयोगनिलयाः सुतन्तुस्तन्तुवर्धनाः शुभांगो लोकसारंगो जगदीशो अमृतासनाः भस्मबुद्धिकरो मेरुरोजस्वी शुद्धविग्रहाः हिरण्यरेतास्तरणिर्मरीचि हिमालयाः महाहद्रो महागर्भाः सिद्धवृन्दारवन्दिताः
व्याघ्र चरमधरो व्याली महाभूतो महानिधिः अमृतांगो अमृतवपुः पंचयज्ञाः प्रभञ्जनाः पंचविंशतितत्त्वज्ञाः पारिजाताः परावराः सुलभाः सुव्रताः शूरो वाङ्गमयैकनिधिर्निधिः वर्णाश्रम गुरुर्वर्णी शत्रुजित्वापनाः आश्रमाः कश्यपणाः कैसामो ध्यानवान चलाचलाः परमाणुभूतो धुर्धयेयः सुपर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकराः अनन्तदृष्टिरानन्दो दण्डो दमयता दमाः अभिवाद्यो महाचार्यो विश्वकर्मा विशारदाः वीतरागो विनीतात्मा तपस्वी भूतभावनाः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियाः कल्याणप्रकृतिः कल्पाः सर्वलोकप्रजापतिः तपस्वी तारको धीमान प्रधानप्रभुरवयाः लोकपालो अन्तर्हितात्मा कल्याणदीः कमलेक्षणाः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियमाश्राः चन्द्राः सूर्याः शनिः केतुर्विरामो विद्रुमाच्छविः भक्तिगम्याः परमं ब्रह्म मृगबाणार्पणो अनघाः ऐद्रीराजालयाः कान्ताः परमात्मा जगद्गुरुः सर्वकर्माचलस्त्वष्टा माङ्गल्यो मङ्गलावृताः महातपा दीर्घतपाः शतविष्टाः शतवीरो ध्रुवाः अह संवत्सरो व्याप्ति प्रमाणं परमं तपाः संवत्सरकरो मन्त्राः प्रत्यय सर्वदर्शनाः अजः सर्वेश्वराः स्निग्धो महारेता महाबलाः योगी योग्यो महारेताः सिद्धः सर्वादिरग्निदाः वसुर्वसुमनाः सत्याः सर्वपापहरो हराः अमृताः शाश्वताः शान्तो बाणहस्ताः प्रतापवान् कमण्डलुधरो धन्वी वेदांगो वेद विनमुनिः राजिष्णुर्भोजनं भोक्ता लोकनेता दुराधराः ऐतीन्द्रियो महामायाः सर्वावासश्चतुष्पथाः कालयोगी महानादो महोत्साहो महाबलाः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दराः निशाचराः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् सर्वहार यमितो गतिः बहुश्रुतो बहुमयो नियतात्मा भवोद्भवाः ओजस्तेजो द्युतिकरो नर्तकः सर्वकामकाः नृत्यप्रियो नृत्याः प्रकाशात्मा प्रतापनः बुद्धः स्पष्टाक्षरो मन्त्राः सन्मानः सार संपल्वाः युगादिकृत ध्युगावर्तो गम्भीरो वृषवानाः इष्टो विशिष्टाः शिष्टेष्टाः सर्वाः सर्वो धनुः अपान्निधिरधिष्ठानं विजयो जयकालवितो प्रतिष्ठिताः परमाणगयो हिरण्यकवचो हरिः वीरोचनाः सुरगणो विद्वेषो विबुधाश्रयाः बालरूपी बलो न माति विवर्तो गहनो गुरुः कर्णं कारणं कर्ता सर्वबन्धविमोचनाः विद्वात्मो वीतभयो विश्वभर्ता निशाकराः वयावसायो वयवस्थानाः स्थानदो जगदादिजाः दुन्दुभो ललितो विश्वो भवात्मा आत्मनि संस्थिताः विश्वेश्वरो वीरभद्रो वीरहावीर्भृद्विराट् वीरचूडामणिर्वेत्ता तीव्रनादो नदीधराः आद्याधारस्त्रिशूलिश्च
शिपीविष्टाः शिवालयाः पालकिल्यो महाचापस् दिग्मांसुर्निधिर्वयाः अभिरामः सुशरणाः सुब्रह्मण्याः सुधापतिः मध्वान् कौशिको गोमान् विश्रामाः सर्वशासनाः ललाटाक्षो विश्वदेहाः साराः संसारचक्रवृत् अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्म वर्चसी परमार्थाः परमयाः संवरो व्याघ्रको अनलाः रुचिर्वन्द्यो वाचस्पतिर्हरपतिः रविर्विरोचनाः सकन्दाः शास्ता वैवस्वतो जनाः युक्तिरुन्नताः कीर्तिश्च शान्तरागाः प्राजयाः कैलासपति कामारीः सविता रविलोचनाः विद्वत्त्वमोवीतभयो विश्वहर्ता अनिवारिताः नित्यो नियतकल्याणाः पुण्यश्रवणकीर्तनाः दूरसर्वा विश्वसहो ध्येयो दुःस्वपन्नासनाः उत्तारको दुष्कृतिः दुर्धर्षो दुःसहो अभयाः अनादिर्भूर्भुवो लक्ष्मीः किरीटित्रिदशाधिपाः विश्वगोप्ता विश्वभर्ता सुधीरो रुचिराङ्गदाः जननो जन्मादिः प्रीतिमान्नीतिमान्नयाः विशिष्टाः काश्यपो भानुर्भीमो भीमपराक्रमाः प्रणवः सप्तधाचारो महाकायो महाधनुः जन्मधिपो महादेवाः सकलागम्पार्गाः तत्त्वातत् विवेकात्मा विभूषणुर्भूतिभूषणाः ऋषिर्ब्राह्मणविजिष्णुर्जन्ममृत्युजरागिताः यज्ञो यज्ञपतिर्यज्वा यज्ञान्तो अमोघविक्रमाः महेन्द्रो दूरभराः सेनि यज्ञाङ्गो यज्ञवाहनाः पञ्चब्रह्मसमुत्पत्तिर्विश्वेशो विमलोदयाः आत्मयोनिर्नादन्तो षड्विंशत् सप्तलोकधृक् गायत्रीवल्लभाः प्रांशु रविश्वावासाः प्रभाकराः शिशुर्गिरिरताः सम्राट् सुषेणः शूरशत्रुः अमोघो अरिष्टमथनो मुकुन्दो विगतज्वराः स्वयं ज्योतिर्नुज्योतिरात्मा ज्योतिर्चञ्चलाः पिङ्गलाः कपिल समस्रुः शास्त्रनेत्रस्त्रीतनुः ध्यानस्कन्धो महाध्यानी निरुत्पत्तिरूपपल्लवाः भगो विवस्वानादित्यो योगाचार्यो बृहस्पतिः उदारकीर्तिरुद्योगी सद्योगी सन्मयाः नक्षत्रमाली राकेशाः साधिष्ठानः षडाश्रयाः पवित्रपाणिः पापारीर्मणिपुरो मनोगतिः हरितपुण्ड्रीकमासीनाः शुक्लाः शान्तो वृषाकपिः विष्णुर्ग्रहपतिः कृष्णाः समर्थो अनर्थनाशनाः अधर्मशत्रुरक्षय्याः पुरुहूताः पुरुष्टुताः ब्रह्मगर्भो वृहद्गर्भो धर्मधेनुर्धनागमाः जगद्धीतैषिषुगताः कुमाराः कुशलागमाः हिरण्यवर्णो ज्योतिष्मानन् नानाभूतधरो ध्वनिः अरोगो नियमाध्यक्षो विश्वामित्रो द्विजोत्तमाः ब्रह्मज्योतिः सुधामा च महाज्योतिरनुत्तमाः मातामहो मातरीश्वा नभस्वान्नागहारद्रिका पुलस्त्याः पुलहो अगस्त्यो जातुकर्ण्याः पराशराः निवारणधर्मधयो विरञ्चो विष्टरस्रवाः
आतम्भुर्निरुद्धो अत्रिध्यानमूर्तिर्महायशाः लोकचूडामणिर्वीरश्चण्डसत्यपराक्रमाः व्यालकल्पो महाकल्पो महावृक्षाः कलाधराः अलङ्करिष्णुस्तवचलो रोचिष्णुर्विक्रोत्तमाः आशु शब्दपतिर्वेगी पल्वना है शिखी सारथी ऐसन सृष्टो अतिथि शक्कर प्रमाथि पापनाशनाः वसु सर्वा कव्यवाहाः प्रतप्तो विश्वभोजनाः जर्यो जराधीशमनो लोहितश्च तनूनपात पृषदस्वो नभो योनिः सुप्रतीकरस्मिश्रः निधागस्तप्नो मेघाः पक्षाः परपुरञ्जयाः मुखानीलः सुनिष्पन्नाः सुरभिः शिशिरात्मकाः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवानाः अंगीरा मुनिरात्रेयो विमलो विश्ववाहनाः पावनः पुरुजिच्छक्रो स्त्रीविद्यो नरवाहनाः मनोबुद्धिरहङ्काराः क्षेत्रज्ञाः क्षेत्रपालकाः तेजो निधिर्ध्याननिधिर्विपाको विघ्नकारकाः अधरो अनुत्तरोधेयो ज्येष्ठो निःश्रेयशालयाः शैलो नगस्तनुर्दोहो दानवारिरिन्दमाः चारुधीरजनकश्चारु विशल्यो लोकशल्यकृत् चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्प्रियाः आमनायो अथ समामनायस्तीरथ देवशिवालयाः बहुरूपो महारूपाः सर्वरूपश्चराचराः न्यायनिर्वाहको न्यायो न्यायगम्यो निरञ्जनाः सहस्रमूर्धा देवेन्द्राः सर्वशस्त्रप्रभञ्जनाः मुण्डो विरूपो विक्रीतो दण्डी दान्तो गुणोत्तमाः पिङ्गलाक्षो अथ हर्याक्षो नीलग्रीवो निरामयाः सहस्रबाहुः सर्वेशाः शरण्याः सर्वलोकभृत् पद्मासनाः परञ्ज्योतिः परापरफलप्रदाः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणाः प्रावरघ्यो बीजेशाः सुमुखाः सुमहास्वनाः देवासुरगुरुर्देवो देवासुरनमस्कृताः देवासुरमहामात्रो देवासुरमहाश्रयाः देवादिदेवो देवऋषिर्देवासुरवरप्रदाः देवासुरेश्वरो दिव्यो देवासुरमहेश्वराः सर्वदेवमयो अचिन्तयो देवात्मा आत्मसम्भवाः ईड्यो अनिशः सुरव्याघ्रो देवसिंहो दिवाकराः विबुधाग्रवरश्रेष्ठाः सर्वदेवोत्तमोत्तमाः शिवध्यानरताः श्रीमान् शिखी श्रीपर्वतप्रियाः जयस्तम्भो विशिष्टम्भो नरसिंहनिपातनाः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपाः नन्दी नन्दीश्वरो नग्नो नग्नव्रतधराः शुचिः लिङ्गाध्यक्षाः सुराध्यक्षो युगाध्यक्षो युगावहाः सवसाः सवसाः स्वर्गाः सवराः सौरमयाः स्वनाः बीजाध्यक्षो बीजकर्ता धनकृदधर्मवर्धनाः दम्भो अदम्भो महादम्बाः सर्वभूतमहेश्वराः शमशाननिलयस्तिष्याः सेतुर्प्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्रम्बको नागभूषणाः अन्धकारिरमखद्वेषि
विष्णुकन्धरपातनाः वीतदोषो अक्षयगुणो दक्षारिः पूषदन्तहृत दुर्जटिः खण्डप्रसूः शकलो निष्कलो अनगाः आधाराः सकलाधाराः पाण्डुराभो मृडो नटाः पूर्णः पूर्णयिता पुण्य सुकुमाराः सुलोचनाः सामगेयाः प्रियकराः पुण्यकीर्तिर्नामयाः मनोजवस्तीर्थकरो जटिलो जीवितेश्वराः जीवितान्तकरो नित्यो वसुरेता वसुप्रियाः सद्गतिः सत्कीर्तिः सक्ताः कालकण्ठाः कलाधराः मानिमान्यो महाकालाः सद्भूतिः सत्प्रायणाः चन्द्रसजीवनाः शास्ता लोकगूढो अमराधिपाः लोकबन्धुर्लोकनाथाः कृतज्ञाः कीर्तिभूषणाः पायक्षराः कान्ताः सर्वशास्त्रवृताम्बराः तेजामयो द्युतिधरो लोकमायो अगणीरणुः शुचिस्मिताः प्रसन्नात्मा दुर्जयो दुरतिक्रमाः ज्योतिर्मयो निराकारो जगन्नाथो जलेश्वराः तुम्बवीणी महाकायो विशोकः शोकनाशनाः त्रिलोकात्मा त्रिलोकेशाः शुद्धः शुद्धिरथाक्षजाः अव्यक्तालक्षणो अव्यक्तो व्यक्ताव्यक्तो विशाम्पतिः वरशीलो वरतुलो मानो मानधनो मयाः ब्रह्मा विष्णुः प्रजापालौ हंसो हंसगतिर्यमाः वेदाधाता विधाता च हत्ता हर्ता चतुर्मुखाः कैलासशिखरावासी सर्वावासी सतां गतिः हिरण्यगर्भो हरिणाः पुरुषाः पूर्वजः पिता भूतालयो भूतपतिर्भूतिदो भुवनेश्वराः संयोगी योगविद् ब्रह्मा ब्रह्मणो ब्राह्मणप्रियाः देवप्रियो देवनाथो देवज्ञो देवचिन्तकाः विस्माक्षः कलाधक्षो वृषाङ्गको वृषवर्धनाः निर्दमो निरहङ्कारो निर्मोही निरूपद्रवा दर्पः दर्पितो दृप्ताः सर्वर्तु परिवर्तकाः सप्तजिह्वाः सहस्रार्चिः स्निग्धाः प्रकृति दक्षिणाः भूतभव्यभवन्नाथाः परभवो भ्रान्तिनाशनाः अर्थो अनर्थो महाकोशाः परकार्ये पंडिताः निष्कण्टकाः कृतानन्दो निर्व्याजी व्याजमर्दनाः सत्त्ववान् सात्विकाः सत्य कीर्तिस्तम्भः कृतागमाः एकम्पितो गुणग्राही नैकात्मा नैकरं कृत् सुप्रीताः सुमुखाः सूक्ष्मः सुकरो दक्षिणो अनलाः स्कन्दाः स्कन्दधरो धूर्याः प्रकटाः प्रीतिवर्धनाः अपराजिताः सर्वसहो विदग्ध सर्ववाहनाः अघृत सवघृताः साध्याः पूर्तमूर्तिर्यशोधराः व्राङ्गशृङ्ग धृग्वायुर्बलवानैकनायकाः श्रुतिप्रकाशः श्रुतिमानेकबन्धुर्नेकधृकाः श्रीवल्लभशिवारम्भाः शान्तभद्राः समञ्जसाः भूषयो भूतिकृद् भूतिर्भूषणो भूतवाहनाः अकायो भक्तकायस्थाः कालध्याने कलावपुः सत्यव्रत महात्यागी निष्ठा शांति प्रायणाः प्रारब्धवृत्तिर्वरदो विविक्ताः श्रुतिसागराः अनिर्विष्णो गुणग्राही कलङ्काककलङ्कः स्वभावरुद्रो मध्यस्थाः शत्रुघ्नो मध्यनाशकाः शिखण्डे कवची शूले चण्डे मुण्डे च कुण्डले
मेखले कवची खड्गी माही संसार सारथी है मृत्यु ही सर्वदृक् सिंहस्तेजो राशिर महामणि असंख्येयो अपरमे आत्मा वीरवान कार्य को विदाः वेद्यो वेदार्थ विद गोप्ता सर्वाचारी मुनीश्वराः अनुत्तमो दुराधर्षो मधुराः प्रियदर्शनाः सुरेशाः शरणं सर्वाः शब्दब्रह्मसतां गतिं कालभक्षाः कलङ्कारीः कङ्कणीकृत वासुकीः महेशवासो महीभर्ता निष्कलङ्को विशृङ्खलाः द्युमणिस्तरणीर्धन्याः सिद्धिदाः सिद्धिसाधनाः निवृताः संवृताः शिल्पो व्यूढोर्शको महाभुजाः एक ज्योतिर्निरातङ्को नरो नारायण प्रियाः निर्लेपो निशे प्रपञ्चात्मा निर्वग्रो व्यग्रनाशनाः शतव्य स्तव प्रियः स्तोता व्यासमूर्तिर्नाकुलाः निर्वद्य पदोपायो विद्या राशिर्विक्रमाः प्रशान्तबुद्धिर्शूद्राः शूद्राः नित्यसुन्दराः धैर्याग्र धुर्योधात्रीशाः साकलयाः सर्वरीपतिः परमार्थ गुरुर्दृष्टिर्गुरुराश्रित वत्सलाः रसोरसज्ञाः सर्वज्ञाः सर्वसत्तावलम्बनाः। भगवान विष्णु प्रोक्त शिव सहस्त्रनाम स्तोत्रम संपूर्णम।